ब्रह्मा तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्ते ज्ञानाज्ञानजलाकया चक्षुषं मेन तम्मेन तस्मै श्री गुरवे नमः। इति गुरुपादकान् पूजयामि। नमो नमः। वैद्येश्वर गुरवे नमो नमः। श्रीकरञ्च पवित्रञ्च रोगदोषनिवारणं लोकैकवशीकरं पुण्यं अस्मन्द्रलोक्यसाधनं दीर्घायुष्मान् भव। तदेव लग्नं सुदिनं तदेव श्रीकरञ्च पवित्रञ्च रोगदोषनिवारणं लोकैकवशीकरं पुण्यं अस्मन्द्रलोक्यसाधनं दीर्घायुष्मान् भव। श्रीकरञ्च पवित्रञ्च रोगदोषनिवारणं लोकैकवशीकरं पुण्यं अस्मन्द्रलोक्यसाधनं दीर्घायुष्मान् भव। दीर्घायुष्याः तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपतेः गौरीपतेः उमापतेः अङ्ग्रेजुगं स्मरामि। मानजं भाजिकं भावं कर्मणा सुमपार्जितं श्रेयशिवस्मरणैरेव व्यवोगदन संशयाः। इति शिवस्तदावारो नक्षत्रं सम्भुजेवज योगक्षयकरणं चैव सर्वं शिवमयं घृणमयं शक्तिमयं भुवमयं जगत्। शुक्लाम्बरधरं विष्णुं तदेवर्णं चतुर्भुजं प्रसन्नाभद्रं ध्यायेत् सर्वविघ्नोपशान्तये। शिवशिवाः शम्भोराज्ञाः प्रवर्धमानस्य आदिप्रमाः तुदीवराधे स्वेदरागर्भे वैवस्वता मन्वन्तरे घट्टाभिवृद्धितमे कलियुगे प्रथमे मुहूर्ते प्रथमे वारस्ये कुम्भोद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे वारस्ये सहाप्यस्मिन् वर्तमाने विपकारिके प्रभुवादे सतिसंवत्सराणां मध्ये मन्मथवर्षणां संवत्सरे दक्षिणायने हेमन्तर्तौ असितपक्षे वासराः वासरयुक्तायां शुभवासरयुक्तायां बुधवासरयुक्तायां शुभयोग शुभहरणा एवं गुणाग्रगुणविशेषेण विशिष्टायाम् अस्यां वर्धमानायां सुवर्धव शिवगोत्रोद्भवस्य तस्मिन् दिने उभयगत्रेणां तस्याः सकुटुम्बानां पूरटादिनक्षत्रे मोहनराजनामधेयानां जन्मोत्सन्याः अस्तानक्षत्रे भवानी नाम्न्यानां उत्तरायणनक्षत्रे जयकुमार नामधेयानां मूलानक्षत्रे जयरञ्जनी नाम्न्यानां रायशरण नामधेयानां क्रीडानक्षत्रे दशानक्षत्रे सुगुणा नाम्न्यानां तस्याः सह कुटुम्बानां सेवस्तेर्य वीर्यविद्या आयुर्दारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थम् इष्टकाम्यां प्रतित्यर्थं धनलाभ धान्यलाभ उद्योगलाभ स्थिरगात्र अनुकूल्यप्रत्यर्थं मानवः विद्यानुकूल्यप्रत्यर्थं व्यवसाय व्यापार कुटुंब अन्योन्यप्रत्यर्थं देहारोग्य गुरुगन्धोप्रत्यर्थं महिलादियकमारोग्य सुखानुकूल्यप्रत्यर्थं इहलोके सकल मङ्गलवाप्त्यर्थं तस्याः देवदेवस्य वल्लभां बालविस्मयेत परमो मृत्युविनायक स्वामी नमः। अनुष्ठितमान मङ्गलकर मन्मथवर्ष स्कन्दषष्ठीविरत पूर्तिदिन तिरुमाङ्गल्यदान उत्सवकारेण विघ्नेश्वर पूजां ब्रह्मकुम्भपूजां पञ्चगव्यपूजां च शुद्धिपुण्याकवाचनं च आचार्येण सङ्कल्पितानेन अहम्मतिवर्षेण दर्भान्द्रस्य अभोवस्प्रस्य कलशं गंधा कुंकुमाक्षतेरभ्यर्च्य वृद्धवाजवेद गंगे मुनि जैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु पूजाद्रव्याणि च आत्मानं च प्रोक्ष्य।
हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां सन्ध्रां हिरण्मयीं लक्ष्मीं जातवेदो महाभाः ताम् आवगजातवेदो लक्ष्मीं मनमगामिनीं यस्यां हिरण्यं विन्देयं कामस्त्वं पुरुषानगम् दीपमहालक्ष्मीविकासनाय नमः दीपमहालक्ष्मीविकेश्वरमूर्ते नमः विद्यावागिसम्भूत्याम् दीपमहालक्ष्मीविकासनाय नमः गन्धकुङ्कुमाक्षतां समर्पयामि दीपमहालक्ष्मीविकासनाय नमः पादारविन्दार्पणमस्तु ओम सिद्धिमहागणपतये नमः ओम ग्लां ग्लूं गणपत्याय नमः ओम ग्लां ग्लूं गणपतिमूर्तये नमः ध्यानम् ओम ओमंकार किमगिरिरुचितं यक्षरूपं तुतेयम् त्रैपुण्यादिलीलं द्रवयति मनसा तेजसो तारवृद्धे जोगेन्द्रो ब्रह्मानन्द्रो श्रीकरेन्द्रत्वयज्ञम् गं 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 गणेशं गजमुखमनुसं व्यासकेत् चिन्तयन्ति मूं ह्लां नमो नमः विद्यादेकाय नमः नेत्रेभ्यो नमः आवागनतेन मुद्रयां दर्शयित्वा आसनवाद्यर्घ्याचमनीं समर्पयामि परिमळ गन्धान्तारयामि गन्धस्योपरि करित्राकुङ्कुममक्षतां समर्पयामि पुष्पैः पूजयामि ओम सिद्धिमहागणपतये नमः ओम चतुर्थी भोजनप्रियाय नमः चतुर्थी जम्भवाय नमः अष्टभैरवसेविताय नमः सिद्धिमहागणपति नानाविधपरिमळपत्रपुष्पाणं समर्पयामि नमो श्रीरूढ्योमादारत्ये नमः आनन्दाय नमः धर्माय नमः ओम ज्ञानाय नमः ओम वैराग्याय नमः ऐश्वर्यवत्माय नमः पद्मस्योपरि ओम करुणाधराय नमः वरमूर्ते नमः ध्यानं नागपादधरं नष्टं नद्रोगस्तुतिविग्रहं ससाङ्गतबलं ध्यायेत् वर्णं मकराजनमिध्यात्वाय नमः ओम विद्यादेकाय नमः नद्राभ्यां नमः त्वाम् इमं मे वर्णस्मृतेकवमृध्याय मृडयत्वं वा सुराजगे तद्ध्वायामि ब्रह्मणा वन्दमानचतासाः तेजमानाभिर्पेः अहेणमानो वर्णैकभोजगं समानाय ब्रह्मोऽसि अस्मात् तरुणपतिपदाभ्यो नमः आवागनतेन मुद्रयां दर्शयित्वा आसनवाद्यर्घ्याचमनीं समर्पयामि परिमळगन्धान्धारयामि गन्धस्योपरि करित्राकुङ्कुममक्षतां समर्पयामि पुष्पैः पूजयामि ओं वरुणाय नमः ओं प्रचेतसे नमः ओं स्वरूपिणे नमः मकरवागनाय नमः गङ्गादि सप्ततीर्थदेवताभ्यो नमः करणे शक्तिसमेत धर्मदेवताभ्यो नमः सकलाराधनैः सुवर्जितम् पंचगव्य पूजान्ततः सन्नुले एकपदं विदाय दर्पैः पुष्पैः प्रसेर्यमन्ति ओं महा शिवदत्तकोटाय नमः पूर्वं कान्ताजोत्तकोटाय नमः दक्षिणं का विद्यात्तकोटाय नमः उत्तरं का वृषत्तकोटाय नमः पश्चिमं का वालत्तकोटाय नमः ऐशान्यां का मृगत्तकोटाय नदिकोटं रोजपुनः उद्योगप्रटपात्राय नमः पूर्वं का सुदान्तपात्राय नमः दक्षिणं का देवत्पात्राय नमः उत्तरं का रत्नोदपात्राय नमः पश्चिमं का वृतात्तपात्राय नमः ऐशान्यां ओंगामव्यक्तपात्राय नमः इति पात्राणि प्रोज्यमध्ये शिरमः ओम ईशानाय नमः हरपुरुषाय नमः घोराय नमः वामदेवाय नमः नमः ओंगामकृतेय यन्द्रजन भूमकेशिकाय नमः हिन्दुजनहौण्डदीर्घाश्राय नमः मध्ये सदाशिवाय नमः ध्यानम् इन्दुनिपपञ्चमुखगस्तदलयुग्मं सोलमर्डङ्गमसि वज्रमभयं स्यात् पाशवरदाङ्कुशमणिद्दगनभामे श्वेतकमलासन सदाशिवस्वरूपम् सदाशिवदेवताभ्यो नमः विद्यावायुर्भ्यो नमः ओं नमो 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 नमः षड्भारं त्र्यवतमुद्रयां दर्शयित्वा ईशानादिपञ्चब्रह्मशिवाय नमः सर्वेषां फलदां पूर्णं निवेद्यम् स्तुवयों ब्रह्मणे नमः सन्तनागरसंतनवपुरदेवितं रूपं प्रकाणवरति रूपवादे नमोस्तुते श्रीरामजीवमात्रायामि शिवैः महादेवं वेदा यावत्पूजा समाप्स्य
नारिकेरमादाय शुद्ध्यर्थमस्रेण प्रक्षाल्य गन्धादिवर्णं गृह्यतो वैद्वा प्रार्थ्य विघ्नराज गणेशान शिवपुत्र विनायक नारिकेरं प्रदाट्टिकं विघ्नानामपकारिणे संदर्शयामि ओं सर्वेभ्यो ब्राह्मणेभ्यो नमः पुण्यागं कुरुद्धं वयं कुर्मः बोध्यनिख्यात पुण्यागं पदेश्यों वाक्यतामुमावहासि वावसन्तु गन्धाः गन्धाभाष्टोऽहम् ओं शान्तिरस्तु पुष्टिरस्तु तुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु धनधान्यसमृद्धिरस्तु ओ ब्राह्मणेभ्यो शुभं भवतु ऐशान्यां भगर्ति हरिद्रश्रमस्तु आग्नेयान्यद्भावं प्रपदेतमस्तु उत्तरे कर्मण्योत्तरोत्तरास्तु सर्वसोन्मस्तु सर्वाः सम्पदाः सन्तु तेन देवा पवित्रेण आत्मानं प्रवडेतः तेन सहस्रधारेण पवमान्यभुनन्तु मां प्राजावध्यं पवित्रं ततोऽध्यामं गृह्णयम् तेन ब्रह्मविदो वयं भूतं ब्रह्मभुनिमः इन्द्र स्वमेधे सहमासनात् सोमस्तुत्यात् मनोजमोराजा प्रपन्नात् पुनातु मां जातवेत्रापूर्तिन्दात् ओम भूर्भुवस्सुवाः तच्चन्द्रोरा भुनिमगे कारुं यज्ञाय कारुं यज्ञपदे देवेहि सुरसुनाः सुतर्मानसेभ्यः ओम गन्धिकाधिपतियन्न सन्नो अस्तुदेवपते चन्द्रस्पदे ओम शान्ति शान्ति शान्तिः ओम यज्ञं मयन्त देवाः तान् कर्माणि प्रथमान्यासन् एकनागं महिमानः सृजन्ति यत्र पूर्वे साध्या सुदेवाः महागुप्तास्थानं ध्वासयामि ओम मन्मे वर्ण सुदेव अध्याय हृदयत्व वा सुराजये तद्वायामि ब्रह्मणा वन्दमान सदा सहाते जमान भगवद्भिः अहे नमो गुरुणे भोजं जमान आयु पुण्यसे अस्मात् धर्मोपदेवताभ्यो नमः पंचभ्यो देवताभ्यो नमः पितास्थानं प्रतिष्ठापयामि शोभनार्थे सेमाय पुनरागमनाय च अमिवाह वास्तोस्पदे विश्वारूपाण्या विसन्न सगासेवये दिनाः शिवगं शिवं शुभगं शुभं शिवगं शिवं शुभगं शुभं शिवगं शिवं शुभगं शुभमण्डपाणं च सर्वं च सकलं च प्रोक्ष्य सर्वे भवान् शुचि भवान्